पुरुष एवेदं यद्भूतं यत्सव्यम् उदामृतत्वस्येता नेनातिरोहते एता बालस्य मणिमा परोध्याय कुस्थपुरुष पारो अस्य विश्वा भूतानि त्रिपालस्यामृतं दिवे त्रिपादोर्ज उदेत्पुरुष पारो अस्य हवात्मना अविष्णु धैकरामतो सासना नष्टने अभी तस्मां पीराज जायता पीराज जो यह पुरुषा सजातों तेरी चला पच्चास भूमियों दाव पुरा यह पुरुषे न विशाद देवा यत्नमधम होता और संधो अस्य सीधा चंग ग्रेष्म यत्न सरदावे सप्तास्य चंबर सया

यतो र श्याम यतः कयदा वेकल्पयन्नम न कनक मर्त्यो बाहु किमुरो रूपरा उच्चदे ब्राह्मणो तुगमासे बाहु राजन्य कृतः ऋतूर तव यस्मै इष्ट पद्नागु स्तोत्र हदयता चन्द्र नामन सोदाता छोहो शु छोसु या अलदा स रुद्र इंद्रश्च अग्निश्च प्राणाद् द्वयः जनयता नाभ्यासि दन्तर्क्षम स्नेष्टोऽद्य समोर्तताम् पद्यं ओमिष्ठस्तोत्राद् तदा लोकाद्मत्कल्पयन्न वेदआहमे संपुरुषं महान्तं आदित्यवर्णं तं सतुवारे सर्वान् रूपान् इति च दिव्रः नामान् कृत्वा अभिवन्दयास्ते

नक्षत्राणि रूपम् अश्विनो यातम् इष्टं मनुषाणा अमम् मनुषाणा सर्वं मनुषाणा ॐ शान्ति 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 हरे खं तच्छत् श्रीलक्ष्मीनाथसिंहस्वामि शरणारविन्दार्पणमस्तु